गङ्गनपतये नमः गजानन भगवान् की जय मुदाकरात्तमोदकं सदा विमुक्तिसाधकं कलादरावतं सकं विलासि लोकरक्षकम् अनायकैकनायकं विनाशिते भदैत्यकं न भाशु नाशकं विनायकम् न तेतरातिकोधिताकस्वरम न मत्सुरारी निर्जर नतापुर सुरेशर निधीवरम गजेशर गणेशरम महेश्वर तमाश्रिए परात्म निरंतर समस्तलोकशंक निरस्त्यकुंजर दरतरोदर वरम वरे भवक्षर कृपाकरं क्षमाकरं मुदाकरं यशस्करं मनस्करं नमस्कृतां नमस्करोमि भास्वरम् अकिञ्चनार्तिमार्जनं चिरन्तनोक्तिभाजनं पुरारि पूर्वनन्दनं सुरारि गर्वचर्वनं प्रपञ्चनाशभीषणं धनञ्जयादिभूषणं कपोलदानवारणं भजे पुराणवारणम् नितान्तकान्त दन्तकान्तिमन्तकान्तकात्मजम् अचिन्त्यरूपमन्तहीनमन्तराय कृन्तनम् ऋदन्तरे निरन्तरं वसन्तमेव योगिना तमेकदन्तमेव तं विचिन्तयामि सन्ततं महागणेश पञ्चरत्नमादरेण योऽन्वहं प्रजल्पति प्रभातके हृदि स्मरन् गणेश्वरम् आरोगता अदोषताम सुसाहितीम सुपुत्रताम समायुतायुरष्ट भूति मभ्युपैति शोचिरात् जय गणेश जय गणेश जय गणेश पाही माम जय गणेश जय गणेश जय गणेश रक्षा माम जय गणेश जय गणेश जय गणेश पाही माम जय गणेश जय गणेश जय गणेश रक्षा एतत् तलं महागणपति अर्पणमस्तु